Jai Jai Shri Sudarshana. This is Shri Gopala Vimshatihi, Step 3. Shriman Venkatanathāryah Kavitarkika Kesari Vedantacharyavaryo me sannidhattam sada hridi. Vande Vrindavanacharam Vallavi Janavallabham. Vande Vrindavanacharam Vallavi Janavallabham. Vande Vrindavanacharam Vallavi Janavallabham. Jayanti Sambhavam Dhama Vaijayanti Vibhushanam. Jayanti Sambhavam Dhama Vaijayanti Vibhushanam. Jayanti Sambhavam Dhama Vaijayanti Vibhushanam. Vacham Nijan Karasikam Prasamikshamaнаha Vaktraravinda Viniveshita Panchajanyaha. Vacham Nijanka Rasikam Prasamikshamaнаha Vaktraravinda Viniveshita Panchajanyaha. Vacham Nijanka Rasikam Prasamikshamaнаha Vaktraravinda Viniveshita Panchajanyaha. Varnatrikona Ruchire Varapundarike Baddhasano Jayati Vallava Chakravarti. Varnatrikona Ruchire Varapundarike Baddhasano Jayati Vallava Chakravarti. Varnatrikona Ruchire Varapundarike Baddhasano Jayati Vallava Chakravarti. Amnaya Gandhirudita Sphuritadharoshtam Asravilekshanam Anukshanam Andahasam. Amnaya Gandhirudita Sphuritadharoshtam Asravilekshanam Anukshanam Andahasam. Amnaya Gandhirudita Sphuritadharoshtam Asravilekshanam Anukshanam Andahasam. Gopaladimbhavapusham Kuhana Jananyaha Pranastanandhayam Avaimi Param Pumamsam. Gopaladimbhavapusham Kuhana Jananyaha Pranastanandhayam Avaimi Param Pumamsam. Gopaladimbhavapusham Kuhana Jananyaha Pranastanandhayam Avaimi Param Pumamsam. Avirbhavatva Nibhrita Bharanam Purastat Akunchitaika Charanam Nibhritanyapadam. Avirbhavatva Nibhrita Bharanam Purastat Akunchitaika Charanam Nibhritanyapadam. Avirbhavatva Nibhrita Bharanam Purastat Akunchitaika Charanam Nibhritanyapadam. Dadhnani Manthamukharena Nibaddhatalam Nathasya Nanda Bhavane Navanita Natyam. Dadhnani Manthamukharena Nibaddhatalam Nathasya Nanda Bhavane Navanita Natyam. Dadhnani Manthamukharena Nibaddhatalam Nathasya Nanda Bhavane Navanita Natyam. Hartum Kumbhe Vinihita Karaswadu Hayyangavinam Drishtva Damagrahana Chatulam Mataram Jatarosham. Hartum Kumbhe Vinihita Karaswadu Hayyangavinam Drishtva Damagrahana Chatulam Mataram Jatarosham. Hartum Kumbhe Vinihita Karaswadu Hayyangavinam Drishtva Damagrahana Chatulam Mataram Jatarosham. Payadishat Prachalita Pado Napagachanna Tishthan Mithya Gopas Sapadinayane Milayan Vishwagopta. Payadishat Prachalita Pado Napagachanna Tishthan मिथ्या गोपः सपदि नयने मीलयन् विश्वगोप्ता। पायादीशत् प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्या गोपः सपदि नयने मीलयन् विश्वगोप्ता। व्रजयोषिदपाङ्गवेधनीयं मधुराभाग्यमनन्यभोग्यमीडे। व्रजयोषिदपाङ्गवेधनीयं मधुराभाग्यमनन्यभोग्यमीडे। व्रजयोषिदपाङ्गवेधनीयं मधुराभाग्यमनन्यभोग्यमीडे। वसुदेव वधूस्तनन्धयं तते किमपि ब्रह्म किशोरभावदृश्यम्। वसुदेव वधूस्तनन्धयं तत् किमपि ब्रह्म किशोरभावदृश्यम्। वसुदेव वधूस्तनन्धयं तत् किमपि ब्रह्म किशोरभावदृश्यम्। परिवर्तितकन्धरं भयेन स्मितफुल्लाधरपल्लवं स्मरामि। परिवर्तितकन्धरं भयेन स्मितफुल्लाधरपल्लवं स्मरामि। परिवर्तितकन्धरं भयेन स्मितफुल्लाधरपल्लवं स्मरामि। विटपित्वनिरासकं कयोश्चिते विपुलोलूखलकर्षकं कुमारम्। विटपित्वनिरासकं कयोश्चित् विपुलोलूखलकर्षकं कुमारम्। विटपित्वनिरासकं कयोश्चित् विपुलोलूखलकर्षकं कुमारम्। निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमाणम्। निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमाणम्। निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमाणम्। यमलार्जुनदृष्टबालकेलिं यमुना साक्षिक यौवनं युवानम्। यमलार्जुनदृष्टबालकेलिं यमुना साक्षिक यौवनं युवानम्। यमलार्जुनदृष्टबालकेलिं यमुना साक्षिक यौवनं युवानम्। पदवीम् अदवीयसीं विमुक्तेः अटवी सम्पदम् अम्बुवाहयन्तीम्। पदवीम् अदवीयसीं विमुक्तेः अटवी सम्पदम् अम्बुवाहयन्तीम्। पदवीम् अदवीयसीं विमुक्तेः अटवी सम्पदम् अम्बुवाहयन्तीम्। अरुणाधरसाभिलाषवंशाम् करुणां कारणमानुषीं भजामि। अरुणाधरसाभिलाषवंशां करुणां कारणमानुषीं भजामि। अरुणाधरसाभिलाषवंशां करुणां कारणमानुषीं भजामि। अनिमेषनिषेवनीयमक्ष्णोः अजहद्यौवनम् आविरस्तु चित्ते। अनिमेषनिषेवनीयम् अक्ष्णोः अजहद्यौवनम् आविरस्तु चित्ते। अनिमेषनिषेवनीयम् अक्ष्णोः अजहद्यौवनम् आविरस्तु चित्ते। कलहायितकुन्तलं कलापैः करणोन्मादकविभ्रमं महो मे। कलहायितकुन्तलं कलापैः करणोन्मादकविभ्रमं महो मे। कलहायितकुन्तलं कलापैः करणोन्मादकविभ्रमं महो मे। अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः। अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः। अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः। अनघस्मितशीतलैरसौ माम् अनुकम्पा सरिदम्बुजैरपाङ्गैः अनघस्मितशीतलैरसौ माम् अनुकम्पा सरिदम्बुजैरपाङ्गैः अनघस्मितशीतलैरसौ माम् अनुकम्पा सरिदम्बुजैरपाङ्गैः अधराहितचारुवंशनालाः मकुटालम्बिमयूरपिञ्छमालाः अधराहितचारुवंशनालाः मकुटालम्बिमयूरपिञ्छमालाः अधराहितचारुवंशनालाः मकुटालम्बिमयूरपिञ्छमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे हरिनीलशिलाविभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे हरिनीलशिलाविभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे अखिलान् अवलोकयामि कालान् महिलाधीन भुजान्तरस्य यूनः अखिलान् अवलोकयामि कालान् महिलाधीन भुजान्तरस्य यूनः अखिलान् अवलोकयामि कालान् महिलाधीन भुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् हृदि मुग्धशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना हृदि मुग्धशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना हृदि मुग्धशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना मदनातुरवल्लभाङ्गनाम् वदनां भोज दिवाकरो युवा मदनातुरवल्लभाङ्गना वदनां भोज दिवाकरो युवा मदनातुरवल्लभाङ्गना वदनां भोज दिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिम् अञ्जनत्विषे महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषित मञ्जुवेणवे कलयामि विमुग्धवल्लवी वलया भाषित मञ्जुवेणवे कलयामि विमुग्धवल्लवी वलया भाषित मञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्ततालैः जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्ततालैः जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्ततालैः अखिल भुवन रक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनाळः अखिल भुवन रक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनाळः अखिल भुवन रक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनाळः चित्राकल्पस्रवसि कलयन् लाङ्गलीकर्णपूरम्। बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं दधानः। चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं दधानः। चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं दधानः। गुञ्जाबद्धाम् उरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी। गुञ्जाबद्धाम् उरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी। गुञ्जाबद्धाम् उरसि ललितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी। लीलायष्टिं करकिसलये दक्षिणेन्यस्य धन्याम् हंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः। लीलायष्टिं करकिसलये दक्षिणेन्यस्य धन्याम् हंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः। लीलायष्टिं करकिसलये दक्षिणेन्यस्य धन्याम् हंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः। मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः। मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः। मेघश्यामो जयति ललितो मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः। प्रत्यालीढस्थितिमधिगतां प्राप्त गाढाङ्कपालिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः। प्रत्यालीढस्थितिमधिगतां प्राप्त गाढाङ्कपालिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः। प्रत्यालीढस्थितिमधिगतां प्राप्त गाढाङ्कपालिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः। भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारिक्रीडा निबिडवसनो वल्लवी वल्लभो नः। भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारिक्रीडा निबिडवसनो वल्लवी वल्लभो नः। भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारिक्रीडा निबिडवसनो वल्लवी वल्लभो नः। वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम्। वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम्। वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललिताम् आस्थितः कुन्दशाखाम्। सव्रीडाभिस्तदनुवसनेताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः। सव्रीडाभिस्तदनुवसनेताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः। सव्रीडाभिस्तदनुवसनेताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः। इत्यनन्यमनसा विनिर्मितां वेङ्कटेश कविना स्तुतिं पठन्। इत्यनन्यमनसा विनिर्मितां वेङ्कटेश कविना स्तुतिं पठन्। इत्यनन्यमनसा विनिर्मितां वेङ्कटेश कविना स्तुतिं पठन्। दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम्। दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम्। दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः। वादिद्विपशिरोभङ्ग पञ्चानन पराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि। श्रीमते निगमान्त महादेशिकाय नमः।